परमश्रद्धेयाः महामहिमशालिनः नेपाल राष्ट्रस्य राष्ट्राध्यक्षाः संस्कृतिमन्त्रालयस्य मन्त्रिणः परमपूज्याः प्रातस्मरणीयाः अनुग्रहायैव चरन्ति नूनम् इतिवत् संस्कृतसमवायम् अनुग्रहीतुमेव दूरात् समायाताः परमपूज्याः स्वामिपादाः अस्य सदसः अध्यक्षमहोदये आचार्ये दीप्ति त्रिपाठी महोदये एवं उपस्थिताः नेपाल संस्कृत विश्वविद्यालयस्य तथा अन्येषाञ्च संस्कृत विश्वविद्यालयानां कुलपतयः अन्ताराष्ट्रीय संस्कृत समवायस्य सचिवादयः विद्वद्वरेण्याः सदस्याः विश्वस्य नानादेशेभ्यः समागताः गीर्वाणवाणी समुपासकाः सर्वेपि बान्धवाः आचार्य काशीनाथ महोदयस्य तद्गणस्य च महत्या श्रद्धया महता परिश्रमेण च संसदीयम् अत्यन्तं सम्पन्ना जाता इति वृषम् अभिनन्द्य सर्वेषाम् अहं स्वागतं करोमि। अयि महानुभावाः, अद्य आषाढस्य प्रथमदिवसः। अद्यैव खलु कविकुलगुरुः कालिदासः समुत्पन्नः। मेघान् दृष्ट्वा स च सन्देशं प्रेषयितुम् ऐच्छत्। मेघसन्देशसमायातः रामगिरितः हिमालयं प्रति सन्देशसमायातः। अधुना हिमालयात् समग्रं विश्वं प्रति मेघसन्देशः गच्छति अस्य संस्कृत विश्व सम्मेलनस्य मुखात्। अत्र तत्र एकः कालिदासः आसीत्, अत्र कालिदासाः सन्ति। एतेषाम् अभिनव कालिदासानां मेघसन्देश क्लाउड मेसेज मेघसन्देशः विश्वं समग्रं विश्वं प्रतिगच्छति इति आषाढस्य प्रथमे दिवसे इदं सम्मेलनं हिमालयस्य अत्र अत्यन्तं परमपावन परिसरे काष्ठमण्डपे समायोजितम् अभूदिति अहं नितरां हृष्यामि। किञ्चिदिव अहं प्रास्ताविकम् अत्र उपस्थापयितुम् इच्छामि। इदं सम्मेलनं विश्व प्रसिद्धे हिमगिरिपर्वतश्रेणीषु विराजमाने काष्ठमण्डपनगरे सर्वे वयं अस्य राष्ट्रस्य राष्ट्राध्यक्षाणां सन्निधौ नवयुगनिर्माणाय कृतसङ्कल्पाः समवेताः। 1972 वर्षे देहल्यां समारब्धस्य विश्वसंस्कृतसम्मेलनस्य अर्धशती सम्पूर्णा। एतेषु 50 वर्षेषु ऊनविंशतिः सभाः सम्पन्नाः। इयञ्च महती ब्रह्मसभा भगवतः पशुपतिनाथस्य सन्निधौ प्रवर्तते। विश्वमञ्चे संस्कृतवाङ्मयस्य तदोविद्यापरम्परायाः अभिनवः इतिहासः रचितः। हिमालयशिखरात् उद्भूतापि संस्कृतगङ्गा वसुमत्याः सप्तद्वीपान् प्रविश्य नानादेशेषु प्रदेशेषु च संस्कृतभागीरथ्याः नयने नैके भागीरथाः प्रायतन्। ते बहवः अत्र समायाताः बहवः प्रातस्मरणीयाश्च भारतीयाः वैदेशिकाश्च विद्वांसः पाश्चात्याः विराजन्ते। तेषां सर्वेषां वयं स्मरणं कुर्मः। साम्प्रतं संस्कृतविद्या तेषामेव हि परिश्रमेण शताधिकदेशेषु विलसति। संस्कृतं न केवलं भाषा अपि तु संस्कृतविद्या। संस्कृतं न केवलं प्राच्यविद्यानाम् अङ्गभूतम् अपि तु आधुनिकविद्यानामपि स्रोतः। अतएव प्रथमाधिवेशने तदानीन्तन भारतराष्ट्रपतिना संस्कृतं भूतवर्तमानयोः सेतुः इति वर्णितम्। अहं तु मन्ये संस्कृतं सर्वसंसेव्यं विश्वसंसेव्यं, संस्कृतं विश्वसंसेव्यं, भविष्यं संस्कृताश्रितं, नवोन्मेष नवाचाराः समाश्रितपरम्पराः इति। अतएव संस्कृतं भविष्यतः सेतुः, न केवलं भूतस्य अपि तु भूतभविष्यत् वर्तमानानां
सेतुर्यं भवति। वेदवाङ्मयस्य सर्वाः प्रार्थनाः भविष्यपराः एव सन्ति। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः भविष्यपराणि। आदौ सम्मेलनमिदं पञ्चधा विभक्तम् आसीत्। विश्वस्तरे संस्कृताध्ययनं तद्योगदानञ्च संस्कृतवाङ्मयम् इतरभाषाश्च संस्कृतिचिन्तनं संस्कृतेतर शास्त्रविज्ञानकलावाङ्मयं संस्कृते शास्त्रविज्ञानकलावाङ्मयं संस्कृतविधानां नानादर्शनमित्येवं रूपेण पञ्चशाखासु विभक्तं सम्मेलनम् अधुना 28 शाखासु विस्तृतं वरीवर्ति। शतमितया संख्यया समारब्धानि सत्राणि अधुना सहस्राधिकसंख्यया शोधपत्राणाम् अभिनवविचाराणां च संगमरूपेण अद्य त्रिविक्रमरूपतां दर्शयन्ति। अहो केवलम् एतावन्न त्रिवेणी संगमः अस्माभिः सम्पादनीयो वर्तते। संस्कृत पाली प्राकृत भाषाणां विच्छेदः अस्माभिः शतवर्षेषु सम्पादितः। एष दोषः आचरितः। अधुना सर्वेषु विद्वत्सु मदीयम् इदं निवेदनं। संस्कृतं नाम न केवलं पुरतः पठ्यमानं श्रूयमाणं च संस्कृतं। संस्कृतं नाम प्राकृत पाली भाषाणां समावेशसहितं संस्कृतमेव संस्कृतम्। अतएव अस्माकं नाटकग्रन्थेषु कुत्रापि न केवलं संस्कृतम् उपलभ्यते, प्राकृतसहितमेव संस्कृतं पठ्यते। अतः संस्कृतमिव प्राकृतभाषाः अपि प्राचीनाः विपुलविषयाः सन्ति। पाली प्राकृतवाङ्मये संस्कृतवाङ्मयेन अविनाभाव सम्बन्धो वर्तते। कालमहिम्ना विभजन विषयतां गत्वा विश्लिष्टाः सञ्जाताः। एतासां पुनः संश्लेषं स्थापयितुं प्रयासः आरब्धः। सप्रयासः अवश्यं करणीयः इति अहं मन्ये। अन्ततो गत्वा पृथग्भावः निरासनीयः। अद्य उदाहरणं दास्यामि। चन्द्रयानं विहितम् अस्माभिः, मङ्गलयानं कृतं। किं चन्द्रयानं मङ्गलयानं केवलं भौतशास्त्रस्य विषयः? किं केवलं भौतशास्त्रेण मङ्गलयानं चन्द्रयानं च साधयितुं शक्यं? न कथञ्चित् शक्यं। यथा सर्वासामपि विद्यानां समावेशस्यैव इदं फलं भवति, तथा संस्कृतविद्यानामपि बहुशास्त्रीयविद्यासमुद्देशः अस्माभिः सम्पादनीयः। अनेन एतासां सर्वासामपि विद्यानां पुरुषार्थोपयोगिता सेत्स्यति। अहम् अन्त्यतः एकं सन्देशम् अत्र पठित्वा विरमामि। अद्य संस्कृतलोकस्य विशिष्टः एकः प्रार्थनाविशेषः अपेक्षितः। जगति सर्वत्र युद्धं विजयते, जगति भेदाः विराजन्ते। अन्ताराष्ट्रीय संस्कृत समवायस्य प्रथमाध्यक्षेण श्री राघवन् महोदयेन काचित् विशिष्टा प्रार्थना कृता। तां प्रार्थनाम् अत्र सम्पाद्य अहं वाग्व्यापारात् विरमामि। मैत्रीं भजत आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत, युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेषु अक्रममाक्रमणं, त्यजत परेषु अक्रममाक्रमणं। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालुः, जनको देवः सकलदयालुः। दां श्रेयो भूयात् सकलजनानां, श्रेयो भूयात् सकलजनानाम्। अद्य एम्.एस्. सुब्बलक्ष्मी महोदयायाः मधुरकण्ठेन एतत् पद्यं भवन्तः शृण्वन्तु इत्युक्त्वा अन्ते अद्य अस्माकं विश्वस्य नानाकोणेभ्यः ये च विद्वांसः समायाताः, तेषां बहु सुन्दरेऽस्मिन् रमणीये नेपालदेशे बहु रमणीयम् आतिथ्यं प्रदत्तम् इत्यतः वयं सर्वे अस्माकं पक्षतः नेपालदेशस्य संस्कृतबन्धूनां कृते अहं सर्वेषां पक्षतः हृदयपूर्णं कार्तज्ञं विनिवेदयामि। नमो नमः। सर्वेभ्यः प्रणामाः।